श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 62तमः सर्गः। स तु राक्षसशार्दूलः निद्रामदसमाकुलः राजमार्गं श्रियाजुष्टं ययौ विपुलविक्रमः। राक्षसानां सहस्रैश्च वृतः परमदुर्जयः गृहेभ्यः पुष्पवर्षेण कीर्यमाणस्तदा ययौ। स हेमजालविततं भानुभास्वरदर्शनं ददर्श विपुलं रम्यं राक्षसेन्द्रनिवेशनम्। स तत् तदा सूर्यैवाभ्रजालं प्रविश्य रक्षोऽधिपतेर्निवेशं ददर्श दूरेऽग्रजमासनस्थं स्वयंभुवं शक्रैवासनस्थम्। भ्रातुः स भवनं गच्छन् रक्षोगणसमन्वितं कुम्भकर्णः पदन्यासैः अकम्पयत मेदिनीम्। सोऽभिगम्य गृहं भ्रातुः कक्ष्याम् अभिविगाह्य च ददर्शोद्विग्नमासीनं विमाने पुष्पके गुरुम्। अथ दृष्ट्वा दशग्रीवः कुम्भकर्णम् उपस्थितं तूर्णम् उत्थाय संहृष्टः सन्निकर्षम् उपानयत्। अथासीनस्य पर्यङ्के कुम्भकर्णो महाबलः भ्रातुर्ववन्दे चरणौ किं कृत्यमिति चाब्रवीत्। उत्पत्य चैनं मुदितः रावणः परिषश्वजे स भ्रात्रा सम्परिष्वक्तः यथावच्चाभिनन्दितः कुम्भकर्णः शुभं दिव्यं प्रतिपेदे वरासनम्। स तदासनमाश्रित्य कुम्भकर्णो महाबलः संरक्तनयनः कोपात् रावणं वाक्यमब्रवीत्। किमर्थम् अहमादृत्य त्वया राजन् विबोधितः शंस कस्माद्भयं तेऽस्ति कोऽद्य प्रेतो भविष्यति। भ्रातरं रावणः क्रुद्धं कुम्भकर्णम् अवस्थितम् ईषत्तु परिवृत्ताभ्यां नेत्राभ्यां वाक्यमब्रवीत्। अद्य ते सुमहान् कालः शयानस्य महाबल सुखितस्त्वं न जानीषे मम रामकृतं भयम्। एष दाशरथी रामः सुग्रीवसहितो बली समुद्रं सबलस्तीर्त्वा मूलं नः परिकृन्तति। हन्त पश्यस्व लङ्कायां वनान्युपवनानि च सेतुना सुखमागम्य वानरैकार्णवीकृतम्। ये रक्षसां मुख्यतमाः हतास्ते वानरैर्युधि वानराणां क्षयं युद्धे
न पश्यामि कदाचन न चापि वानरा युद्धे जितपूर्वाः कदाचन तदेतद्भयमुत्पन्नं त्रायस्वे मां महाबला नाशयत्वमिमान् अद्य तदर्थं बोधितो भवान् सर्वक्षपितकोशञ्च सत्वमभ्यवपद्य मां त्रायस्वे मां पुरीं लङ्कां बालवृद्धावशेषिताम् भ्रातुरर्थे महाबाहो कुरु कर्म सुदुष्करम् मयैवं नोक्तपूर्वो हि कश्चिद्भ्रातः परन्तप त्वयि अस्ति तु मम स्नेहः परा सम्भावना च मे दैवासुरेषु युद्धेषु बहुशो राक्षसर्षभा त्वया देवाः प्रतिव्यूह्य निर्जिताश्चासुरायुधि तदेतत्सर्वमातिष्ठ वीर्यं भीमपराक्रमा न हि ते सर्वभूतेषु दृश्यते सदृशो बलिः कुरुष्व मे प्रियहितमेतदुत्तमम् यथा प्रियं प्रियरणबान्धवप्रिया स्वतेजसा विधमसपत्नवाहिनीं शरद्घनं पवनैवोद्यतो महान् इति आर्षे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 62तमः सर्गः।